आंतरहृदय प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं खञ्जरथाङ्गशङ्खगदाधरं धारणया स्मरन्ति। योग्यता तारतम्येन अधिकारिणः स्मरणे अपि अधिकारिषु मध्ये भक्तेषु मध्ये कश्चन किञ्चित् तारतम्यं भवति। सर्वे जनाः एकरूपेणैव भगवत्प्रार्थनां स्मरणं न कुर्वन्ति। तदेव उच्यते स्थूलरूप उपासना योग्यानां तदुपास्त्यं। भगवतः ब्रह्माण्डव्याप्तं स्थूलं रूपं वर्तते। तादृशस्थूलरूपस्य उपासनां कुर्वन्ति केचन अधिकारिणः। अनन्तरं केचन एवम् उपासनां कुर्वन्ति स्वदेह हृदयकमलकर्णिका निकेतन निकेतनात्म उपासना योग्यानाम्। अर्थात् स्वदेहस्य हृदयं यद्वर्तते तादृश हृदयकमले या कर्णिका वर्तते तात् कर्णिका मध्ये भगवन्तं दृष्ट्वा उपासनां कुर्वन्ति। स्वकीय हृदये एव भगवन्तं दृष्ट्वा उपासनां कुर्वन्ति। ते जनाः अन्याः, अधिकारिणः अन्याः। ब्रह्माण्डमध्ये व्याप्तं यद् भगवद्रूपं वर्तते तद्दृष्ट्वा केचन अधिकारिणः उपासनां कुर्वन्ति। तदुक्तम् अस्माभिः। इदानीं किमुच्यते? केचित् स्वदेहान्तरहृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्जरथाङ्गशङ्खगदाधरं धारणया स्मरन्ति। केचित् पुनः आत्मा उपासनयोग्याः, अर्थात् स्वकीय हृदये यः आत्मा वर्तते तादृश आत्मानम् उपासितुं तेषां योग्यता वर्तते। एवञ्च आत्म उपासनयोग्याः वर्तन्ते ते केचित् जनाः। ते किं कुर्वन्ति? स्वदेहान्तर्गत हृदय आकाशे स्वदेहः वर्तते, तत्र हृदयं वर्तते। एतस्मिन् हृदये एव कमलं वर्तते। तत्कर्णिकायाम् आत्मानं दृष्ट्वा उपासनां कुर्वन्ति। अत्र विद्यमानः परमात्मा कथं वर्तते इति चेत् प्रादेशमात्रं प्रादेशपरिमाणं वर्तते। अनन्तरं कञ्जं, कञ्जं नाम कं नाम जलं, जले जायते इति कञ्जं, कमलम् इत्यर्थः। कञ्जं नाम कमलं, पद्मं। रथाङ्गं नाम सुदर्शनं, शङ्खं पाञ्चजन्यं, गदां कौमुदिकीं गदां धारयति। अर्थात् शङ्खचक्रगदापद्मधारिणं भगवन्तं तत्र दृष्ट्वा उपासनां कुर्वन्ति। तं धारणया, अर्थात् तैलधारावत् अखण्डितमनोवृत्त्या केचन अधिकारिणः स्मरन्ति निरन्तरम्। इदानीं तथैव अभूत्। कः? ध्रुवः किम् अकरोत्? यदा ध्रुवः भगवतः उपासनां कर्तुं प्रवृत्तवान् तदा स्वकीय हृदये यत् कमलं वर्तते तत्रैव प्रादेशपरिमितं शङ्खचक्रगदायुक्तं वासुदेवरूपिं रूपिणं भगवन्तम् एव सः दृष्ट्वा
तमेव सुस्मरन् उपासनां चकार। यदा भगवान् ध्रुवस्य पुरतः आगतवान् तदानीमपि ध्रुवः स्वकीय चक्षुषी न उन्मीलितवान्। तदानीं भगवान् किमकरोत्? तद् हृदये शङ्खचक्रगदायुक्तं स्वकीयमेव यद् वासुदेवरूपम् आसीत् तद्रूपं सः तिरोदधे। तद्रूपं सः तद्रूपं तत्र निष्कासयामास। तदानीं ध्रुवः अत्यन्तं भीतः सन् चक्षुषी उन्मील्य पुरतः पश्यति। पुरतः तदेव शङ्खचक्रगदायुक्तं भगवतः वासुदेवरूपं पुरतः आसीत्। अतः अत्र ध्रुवः किमकरोत्? उपासनां तैलधारावत् निरन्तरं स्मरति स्म। कं स्मरति स्म? भगवन्तं स्मरति स्म। कुत्र? स्वकीय हृदयकमले। एवञ्च केचन अधिकारिणः स्वकीय हृदयकमले एव भगवतः उपासनां कुर्वन्ति। अन्ये केचन पुनः विशिष्टज्ञानिनः जगद्व्याप्तं ब्रह्माण्डव्याप्तं यद् भगवद्रूपं विशालं वर्तते तद् दृष्ट्वा तस्य उपासनां कुर्वन्ति इति उक्तम्। एवम् उत्तमाधिकारिणां ध्यानम् एवञ्च ते उत्तमाधिकारिणः के उत्तमाधिकारिणः? ये ब्रह्माण्डव्याप्तं भगवद्रूपं पश्यन्ति तद्दृष्ट्वा स्मरणं ये कुर्वन्ति उपासनां कुर्वन्ति ते उत्तमाधिकारिणः। स्वकीय हृदये भगवन्तं दृष्ट्वा ये स्मरन्ति उपासनां विधास्यन्ति ते तावद् उत्तमाधिकारिणः न भवन्ति। अतः तत् मध्यमाधिकारिणः इति उच्यते। अतः ते उत्तमाधिकारिणः, एते मध्यमाधिकारिणः। एवञ्च मध्यमाधिकारिणां विवक्षायाम् एतदुक्तम्। अधमाधिकारी विवक्षायां तु स्वश्चासौ देहश्च स्वदेहः इति मध्यमाधिकारी विवक्षायां वक्तव्यम्। अधमाधिकारी विवक्षायां तु स्वस्य देहः स्वरूपभूतस्य स्वामिकस्य वा देहस्य अंतर्मध्ये यद् हृदयं तत्र यः अवकाशः तस्मिन् प्रदेशे वसन्तं भगवन्तं स्मरन्ति प्रादेशमात्रम् इति उक्तम्। प्रादेशमात्रम् इत्यस्य अर्थः कः? तर्जनी अंगुष्ठयोः विस्तारः प्रादेशमात्रम् इति उच्यते। तर्जनी अंगुष्ठम् एतयोर्मध्ये यः अवकाशः वर्तते तत् प्रादेशः इति उच्यते। प्रादेशमात्रं भगवन्तं पश्यन्ति इत्यस्य अर्थः कः? अत्र आरभ्य एतत्पर्यन्तम् एतादृश परिमितं शङ्खचक्रगदायुक्तं भगवन्तं ते पश्यन्ति इति एतावदुक्तम्। एवञ्च अत्र अधमाधिकारिविवक्षायाम् एवं मध्यमाधिकारिविवक्षायां कथं? स्वदेहान्तर्हृदयावकाशे इति ते स्वश्चासु देहश्च स्वदेहः स्वदेहे एव तत्र ते पश्यन्ति, ये ते हृदये पश्यन्ति। स्वस्य देहः स्वरूपभूतस्य स्वस्वामिकस्य वा देहस्य अंतर्मध्ये स्वरूपभूत देहांतर्मध्ये अधमाधिकारिणः पश्यन्ति।
इति अत्र व्याख्यानस्य विशेषः वर्तते। प्रसन्नवक्त्रं नलिनायतक्षणं कदम्बकिञ्जल्कपिशङ्गवाससं लसन्महाहार हिरण्यमङ्गदं स्फुरन्महारत्नकिरीटकुण्डलम्। भगवन्तं पश्यन्ति किल, भगवत्स्वरूपं कथं भवति, कथं वर्तते तत्र भगवान् इति चेत् इदानीं श्लोकचतुष्टयेन भगवतः स्वरूपमेव अत्र विव्रियते। कथं वर्तते? अस्माकं हृदयाकाशे प्रादेशमात्रं यदि भगवन्तं वयं पश्यामः, शङ्खचक्रगदायुक्तः वर्तते भगवान्। अपि च कथं वर्तते भगवत्स्वरूपम् इति चेत् एवं प्रसन्नवक्त्रं, तस्य वदनम् अत्यन्तं प्रसन्नं वर्तते। नलिनायते क्षणं, कमलवत् विस्तारित ईक्षणं नेत्रं, तस्य प्रत्येकं नेत्रं कमलवत् विस्ताररूपं वर्तते। कदम्बकिञ्जल्कपिशङ्गवाससम्, अनन्तरं नलिनवत् रक्तपद्मवत् आयते दीर्घे ईक्षणे यस्य सः नलिनायते क्षणः तम्। अनन्तरं कदम्बकिञ्जल्कपिशङ्गवाससं, कदम्बः इति वर्तते, कदम्बवृक्षः इति वृक्षविशेषः। हिमालयमध्ये कदम्बवृक्षाः सन्ति इति वर्णनं क्रियते। एवञ्च वृक्षेण तत्पुष्पम्, अर्थात् कदम्बवृक्षे यत् पुष्पं विकसति तत्पुष्पे कदम्बपुष्पस्य किञ्जल्काः इत्यस्य केसराः, पुष्पे मध्ये केसराः भवन्ति। थ्रेड्वत् दृश्यते किल, तत् केसराः इत्युच्यन्ते। तद्वत् पिशङ्गवाससि, तत् कथं भवति? पीतवर्णयुक्तं भवति। तद्वत् पीते वाससि यस्य सः, तद्वत् पीते वाससि यस्य सः पीतवासाः तं पीतवाससम्, अर्थात् उपरि विद्यमानम् एकं वस्त्रम्, अधोभागे विद्यमानम् एकं वस्त्रम्, अतः वासः वाससी इति उक्तम्। वाससी इत्यस्य वस्त्रद्वयम्, उत्तरीयम् एकम्, अधोभागे वेष्टनार्थम् एकम् इति वस्त्रद्वयं धृतवान्। तत् वस्त्रं किं वर्णयुक्तं? पीतवर्णयुक्तं। कथं वर्तते तत् पीतं? कदम्बकिञ्जल्कपिशङ्गवत् वर्तते। कदम्बवृक्षस्य केसराः यथा पीतवर्णं भवति, तद्वत् पीतवर्णयुक्त वस्त्रम् उपरि एकम् उत्तरीयं वस्त्रं धृतवान्, अधोभागे पुनः एकं वस्त्रं धृतवान्। कः? भगवान्। अनन्तरं लसन्महाहार हिरण्मयाङ्गदं, लसन्महाहार हिरण्मयाङ्गदं, लसंश्चासौ महाहारश्च लसन्महाहारः, महांश्चासौ हारश्च महाहारः, लसत् महाहारः यस्य सः लसन्महाहारः, सः महाहारं धृतवान्, शोभायमानं दीर्घं हारं स्वकण्ठे निक्षिप्तवान् भगवान्। हिरण्मयाङ्गदम् इति उक्तम्। हिरण्मयानि अङ्गदानि यस्य सः हिरण्मयाङ्गदः। हिरण्मयानि अङ्गदानि, अङ्गदं नाम अत्र भुजयोः
भागे विद्यमानम् आभरणं भूषणम् अंगदम् इत्युच्यते। अत्र अत्र च तादृश सुवर्णमय अंगदानि तत्र भासन्ते। एवञ्च हिरण्मयानि अंगदानि यस्य सः हिरण्मयाङ्गदः। एवञ्च लसन्महाहारश्चासौ हिरण्मयाङ्गदश्च लसन्महाहार हिरण्मयाङ्गदः। एवञ्च शोभायमानं दीर्घं हारं धृतवान् सुवर्णमय अंगदानि अपि सः धृतवान्। तादृशः भगवान् वर्तते। तं स्फुरन्महारत्नकिरीटकुण्डलम् अनन्तरं स्फुरन्महारत्नकिरीटकुण्डलं स्फुरन्ति अत्यन्तं प्रकाशवन्ति कान्तिमन्ति महान्ति च तानि रत्नानि च महान्ति रत्नानि अर्थात् महत् महती महन्ति महन्ति च तानि रत्नानि च महारत्नानि। तानि महारत्नानि कथं वर्तन्ते? स्फुरन्ति। एवञ्च स्फुरन्ति च तानि महारत्नानि च स्फुरन्महारत्नानि। स्फुरन्महारत्नानि ययोस्ते स्फुरन्महारत्नकिरीटकुण्डले। किरीटश्च किरीटञ्च कुण्डलञ्च किरीटकुण्डले। किरीटकुण्डले कथं वर्तेते? भगवतः किरीटं तथा कुण्डलं तत् कथं वर्तेते इति चेत् स्फुरन्महारत्नकिरीटकुण्डलम् इति उक्तम्। एवञ्च स्फुरन्महारत्नानि ययोः ते स्फुरन्महारत्न किरीटकुण्डले यस्य सः स्फुरन्महारत्नकिरीटकुण्डलः इति विशेषः। अर्थात् स्फुरन्ति शोभायमानानि महान्ति च रत्नानि तादृशरत्नैः युक्तम् इत्यपि वक्तुं शक्यते। तैः युक्तं किरीटं कुण्डले च कुण्डलं कुण्डले यतः कुण्डलद्वयं किरीटं पुनः एकमेव। एवञ्च किरीटं च कुण्डले कुण्डले च यस्य सः स्फुरन्महारत्नकिरीटकुण्डलः इति भवति। तं तादृशम् अर्थात् प्रकाशमानमहारत्नैः युक्तं किरीटं धृतवान्। तथैव प्रकाशमानरत्नैः विरचितं कुण्डले च धृतवान् इति अत्र अर्थः। उन्निद्र हृत्पङ्कजकर्णिकालये योगेश्वर आस्थापितपादपल्लवम् श्रीलक्षणं कौस्तुभरत्नकन्धरम् अम्लानलक्ष्म्या वनमालयाञ्चितम्। पुनः कथं वर्तते भगवान् इति तदुच्यते। उन्निद्र उन्निद्रस्य इत्यस्य अर्थः कः? उन्निद्रं नाम विकसितं, निद्रितं नाम मुकुलितम्। उन्निद्रं नाम विकसितम्। उन्निद्रं विकसितं यत् हृत्पङ्कजं तदुच्यते। यद् यद् उन्निद्रं यत् हृत्पङ्कजं हृत्कमलं तस्य कर्णिकैव आलयः। कर्णिका इति वर्तते पद्ममध्ये, तादृशकर्णिका एव आलयः। तस्मिन् आलये योगेश्वरैः अर्थात् सनकादिभिः आस्थापितौ सन्निधापितौ पादपल्लवौ यस्य सः उन्निद्रहृत्पङ्कजकर्णिकालये
योगेश्वरास्थापित पादपल्लवम् इति अर्थात उन्निद्र हृत्पंकज कर्णिकालये अर्थात विकसित कर्णिकालये स्थानं तस्मिन् योगीश्वरैः आस्थापितौ पादपल्लवौ यस्य सः योगीश्वरैः अर्थात सनकादिभिः आस्थापितौ सन्निधापितौ पादपल्लवौ यस्य सः योगेश्वरास्थापित पादपल्लवः अर्थात अत्र किं उक्तं स्यात् इदानीं हृत्कमलमध्ये सनकादिभिः भगवतः यत् पादपल्लवं वर्तते तत् पादपल्लवम् अत्र स्थापितवन्तः इत्यर्थः। अनन्तरं श्रीरेव लक्षणं चिह्नं यस्य वक्षसि सतत श्रीलक्षणं श्रीः साक्षात् लक्ष्मीः एव लक्षणं चिह्नं कुत्र वक्षसि यस्य सः श्रीलक्षणः तं श्रीलक्षणम् अर्थात् लक्ष्मीं वक्षस्थले धृतवान् भगवान् लक्ष्मीं वक्षस्थले धृतवान् तस्य पादपल्लवं योगीश्वराः स्वकीय हृदय मध्ये स्थापितवन्तः भगवान् विष्णुः स्वकीय वक्षसि लक्ष्मीं धृतवान् अनन्तरं कौस्तुभरत्नकन्दरम् अनन्तरं कौस्तुभं यद् रत्नं वर्तते कौस्तुभाख्यं यद् रत्नं वर्तते तत् कौस्तुभं रत्नं कौस्तुभम् इति कुतः उच्यते रत्नस्य पद्मावती भगवता रत्नं धृतं कौस्तुभं रत्नं कुतः इति चेत् कुस्तुभात् जातः कौस्तुभम् कुस्तुभ नाम समुद्रः समुद्रमध्ये समुद्रमथनं सञ्जातं किल समुद्रमथनमध्ये इदं कौस्तुभं रत्नं सञ्जातम् एवञ्च कुस्तुभात् समुद्रात् जातं कुस्तुभः इति कः अर्थः एतस्य शब्दस्य? कुस्तुभात् कुस्तुभं कुस्तुभं नाम समुद्रं कुतः समुद्रम् एतेन शब्देन रूढिः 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 कुस्तुभम् अतः कौस्तुभं तादृशरत्नेन युक्ता कन्धरा कन्धरा नाम कण्ठः एवञ्च कण्ठमध्ये कौस्तुभरत्नं धृतवान् अतः कौस्तुभरत्नकन्दरं कौस्तुभरत्नम् अथवा कौस्तुभं तेन रत्नेन कौस्तुभं च तद् रत्नं च कौस्तुभरत्नं कौस्तुभरत्नेन युक्ता कन्धरा यस्य सः कौस्तुभरत्नयुक्तकन्दरः तं कौस्तुभरत्नयुक्तकन्दरम् इति विग्रहवाक्यं करणीयम् अनन्तरम् अम्लानलक्ष्म्या अम्लाना अनवलोनवत् अतान्ता लक्ष्मीः अनवलोनवत् अवलोनं नाम छिद्रं छिद्रं न भवति अनवलोनवत् अतान्ता लक्ष्मीः अतः एतदुच्यते अम्लाना लक्ष्मीः कदापि म्लानतां न गच्छति अस्माभिः यश्च हारः ध्रियते सः हारः एकस्मिन् दिने समीचीनं भवति अपरदिने म्लायते परन्तु भगवतः कण्ठे यः हारः वर्तते सः हारः
कदापि म्लानतां न गच्छति। अतः अम्लाना लक्ष्मीः, लक्ष्मीः नाम शोभा, तादृशशोभा यस्या सा अम्लानलक्ष्म्या तया अंचितम्, अम्लानलक्ष्म्या वनमालया, तादृशवनमाला इति या माला वर्तते सा वनमाला कदापि म्लानतां न गच्छति। अतः अम्लानलक्ष्म्या वनमालया अंचितं युक्तं पूजितं, भक्तैः पूजितं, तादृशं भगवन्तम् अपश्यन् अधिकारिणः योगीश्वराः स्वकीय हृदय मध्ये इति भगवतः स्वरूपम् उच्यते अत्र। उन्निद्रहृत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवम् श्रीलक्षणं कौस्तुभरत्नकन्धरम् अम्लानलक्ष्म्या वनमालयाञ्चितम् विभूषितं मेखलयाङ्गुलीयकैर्महाघनधनैः नूपुरकङ्कणादिभिः स्निग्धामलैः कुञ्चितनीलकुन्तलैः विरोचमानाननहासपेशलम्। पुनः उत्तरत्र उच्यते। हरये नमः। श्रीकृष्णार्पणमस्तु। धन्यवादः आचार्य। शोभनम्। हरे नमः। हरे नमः। तुलसी मम हरे नमः। आरोग्यं मम हरे आरोग्यं सम्यक् नास्ति, अतः वक्तुम् उत्साहो नास्ति। I am not too much fit to take the class. धन्यवादः आचार्य। हरे